शिरसा देवं गौरीपुत्रं विनायकं भक्तावाचुं स्वरे नित्यम् आयुर्कामार्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाश्च गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्र धूम्रवर्धनं तथार्थकं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशतानि नामानि त्रिसन्धं यं पठिन्नरा न च विघ्नभयं तत्र सर्वसिद्धिं करो प्रभु विद्यार्थी लभते विद्याधनार्थी लभते धनं पुत्रार्थी लभते पुत्रा मोक्षार्थी लभते गतिं जपेत् गणपति स्तोत्रं षड्विष्मासे फलं लभेत् संवत्सरेण सिद्धिं च लभते नाथ संशया अष्टव्य ब्राह्मणेच्च लिखित्वा या समर्पयेत् तस्य विद्या भवे सर्वा गणेशस्य प्रसादता इति श्रीनारायणपुराणे संकटनिरसनं गणेशस्तोत्रं सम्पूर्णम्।